गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामभित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। आगीसाद्यास्व मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालु नान्यं देव नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। हरिः ओम्। विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विस्मयं परमं गत्वा विश्वामित्रम् अथाब्रवीत्। अत्यद्भुतमिदं ब्रह्मन् कथितं परमं त्वया गङ्गावतरणं पुण्यं सागरस्यापि पूरणं। तस्य सा सर्वरी सर्वा सह सौमित्रिणा तदा जगामचिन्तयानस्य विश्वामित्रकथां शुभां। ततः प्रभाते विमते विश्वामित्रं महामुनिम् उवाच राघवो वाक्यं कृताह्निकमरिन्दिमः। गता भगवती रात्रिः श्रोतव्यं परमं श्रुतं क्षणभूते वनौ रात्रिः संवृत्तेयं महातपः। इमां चिन्तयतः सर्वां निखिलेन कथां तव तरामसरितां श्रेष्ठां पुण्यां त्रिपथगां नदीं। नौरेशा हि सुखास्तीर्णा ऋषीणां पुण्यकर्मणां भगवन्तमितः प्राप्तं ज्ञात्वा त्वरितमागता। तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः सन्तारं कारयामास सर्षिसङ्घः स राघवः। उत्तरं तीरमासाद्य सम्पूज्य ऋषिगणं तदा गङ्गाकूले निविष्टास्ते विशालां ददृशुः पुरीं। ततो मुनिवरस्तूर्णं जगामसः राघवः विशालां नगरीं रम्यां दिव्यां स्वर्गोपमां तदा। अथ रामो महाप्राज्ञो विश्वामित्रं महामुनिं प्रपच्छ प्राञ्जलिर्भूत्वा विशालामुत्तमां पुरीं। कतरो राजपुंसोऽयं विशालायां महामुने श्रोतुमिच्छामि भद्रन्ते परं कौतूहलं हि मे। तस्य तद्वचनं श्रुत्वा रामस्य मुनिपुङ्गवः आख्यातुं तत्समारेभे विशालस्य पुरातनं। श्रूयतां रामशक्रस्य कथां कथयतः शुभाम्। अस्मिन् देशे तु यद्वृत्तं तदपि शृणु राघव। पूर्वं कृतयुगे रामादितेः पुत्रा महाबलाः अदितेश्च महाभागा वीर्यवन्तः सुधार्मिकाः। ततस्तेषां नरश्रेष्ठा बुद्धिरासीन्महात्मनाम् अमरा अजराश्चैव कथं स्यामनिरामयाः। तेषां चिन्तयतां राम बुद्धिरासीन्महात्मनां क्षीरोदमथनं कृत्वा रसं प्राप्स्याम तत्र वै। ततो निश्चित्य मथनं योक्त्रं कृत्वा च वासुकिं मन्थानं मन्दरं कृत्वा ममन्धुरमितौजसः। अथ वर्षसहस्रेण योक्त्रसर्पशिरांसि च नमन्त्यति विषं तत्र ददं सुर्दशनैः शिलाः। उत्पपाताग्निसङ्कासं हालहालमहाविषं तेन दग्धं जगत्सर्वं सदेवासुरमानुषम्। अथ महादेवं शङ्करशरणार्थिनः जग्मुः पशुपतिं रुद्रं त्राहि त्राहीति तृष्टुवुः। एवमुक्तस्ततो देवैः देवदेवेश्वरप्रभुः प्रादुरासीत्
ततोऽत्रैव शङ्खचक्रधरो हरिः उवाचैनं स्मितं कृत्वा रुद्रं शूलभृतं हरिः दैवतैर्मथमान्येतु यत्पूर्वं समुपस्थितं तद्वतीयं सुराश्रेष्ठा सुरानामग्रजोऽसि यत् अग्रपूजामिमां मत्वा गृहानेदं विशं प्रभो इत्युक्त्वा च सुरश्रेष्ठः तत्रैवान्तरधीयत देवतानां भयं दृष्ट्वा श्रुत्वा वाक्यं तुषार्ङ्गिनः हालाहलं विशङ्घोरं सजग्राहामृतोपमं देवान् विसृज्य देवेशो जगाम भगवान् हरः ततो देवासुराः सर्वे ममन्थु रघुनन्दन प्रविवेशाथ पातालं मन्थानः पर्वतो नघा ततो देवाः स गन्धर्वाः तुष्टुभुर्मधुसूदनं त्वं गतिः सर्वभूतानां विशेषेण दिवौकसाम् पालयास्मान् महाभागो गिरिमुद्धर्तुमर्हसि इति श्रुत्वा हृषीकेशः कामठं रूपमास्थितः पर्वतं पृष्ठतः कृत्वा शिष्ये तत्रो दधौ हरिः पर्वताग्रन्थुलोकात्मा हस्तेनाक्रम्य केशवः देवानां मध्यतस्थित्वा ममन्थः पुरुषोत्तमः अधवर्षसहस्रेण सदण्ड कमण्डलुः पूर्वं धन्वन्तरिर्नाम अप्सराश्च सुवर्चसः अप्सु निर्मथना देव ससस्तस्माद्वरस्त्रियः उत्पेतुर्मनुजश्रेष्ठ तस्मादप्सरसो भवन् 60 कोट्यो भवंस्तासाम् अप्सराणां सुवर्चसाम् असङ्ख्येयास्तु काकुत्स्थायास्तासां परिचारिकाः नतास्मत्प्रतिगृह्णन्ति सर्वे ते देवदानवाः अप्रतिग्रहणात्ताश्च सर्वाः साधारणाः स्मृताः वरुणस्य ततः कन्या वारुणी रघुनन्दन उत्पपातमहाभागमार्गमाना परिग्रहं दितेः पुत्रानतां राम जगृह वरुणात्मजाम् अदितेस्तु सुता वीरा जगृहुस्तामनिन्दिताम् असुरास्तेन दैतेयासुरास्तेनादिते सुताः पृष्टाः प्रमुदिताश्चासन् वारुणी ग्रहणात्सुराः उच्चैश्रवाः यश्रेष्ठो मणिरत्नं च कौस्तुभम् उदतिष्ठत् नरश्रेष्ठ तथैवामृतमुत्तमम् अथ तस्य कृते राम महानासीत् कुलक्षयः अदितेस्तु ततः पुत्रादितेः पुत्रान् असूदयन् एकतोऽभ्यागमन् सर्वे ह्यसुरा राक्षसैः सह युद्धमासीन्महाघोरं वीरत्रैलोक्यमोहनं यदा क्षयं गतं सर्वं तदा विष्णुर्महाबलः अमृतं सोहरत्तूर्णं मायामास्थाय मोहिनीं ये गताभिमुखं विष्णुम् अक्षयं पुरुषोत्तमं संविष्टास्ते तदा युद्धे विष्णुना प्रभविष्णुना अदितेरात्मजा वीरादितेः पुत्रान् निजघ्निरे तस्मिन् घोरे महायुद्धे दैत्येयादित्ययोर्भृशं निहत्यदिति पुत्रांश्च राज्यं प्राप्य पुरन्धरः ससासमुदितो लोकान् सर्षिसङ्घान् सचारणान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 45 सर्गः एतत्फलं రామచంద్రార్పణమస్తు। ఈ యొక్క సర్గ అంతయు కూడా ఈ 45వ సర్గ జాతకంలో రవి మహాదశ జరుగుతున్నప్పుడు రవి అంతర్దశ జరుగుతుంది. ఆ రవి అంతర్దశ జరుగుతున్నప్పుడు ఈ సర్గ భక్తి శ్రద్ధలతో రవి అంతర్దశ అంతా కూడా ఎవరైతే చక్కగా పారాయణ చేస్తారో, ఎవరైతే శ్రద్ధగా వింటారో ఈ సర్గని, వారికి చక్కనైనటువంటి ఆరోగ్యము, అలాగే ఆ యొక్క రామచంద్రుని దయ వల్ల జాతక ప్రభావం ఏమీ కూడా ప్రభావం చూపకుండా
రాబోయేటువంటి ప్రమాదాలను అరికట్టి చక్కగా చక్కనైనటువంటి ఆరోగ్యాలు, జాతక ప్రభావాన్ని తగ్గించి చక్కగా ఆయురారోగ్యాలతోటి ఆ రామచంద్రుల వారు చక్కగా కాపాడుతారు. అందులో ఎటువంటి అనుమానం కూడా లేదు. అయితే ఈ యొక్క రవికి ఈ యొక్క సర్గ పారాయణ చేయాలి. రవి మహాదశ అంతయు కూడా పారాయణ చేయవలసినటువంటి సర్గ మొన్నటి వీడియోలో చేయడం జరిగింది. కాబట్టి ఈ 2 వీడియోలు కూడా రవి మహాదశలో రవి అంతర్దశ జరుగుతున్న వారంతా కూడా చక్కగా విని ఆ రామచంద్రుని యొక్క సీతామాత యొక్క కృపకు పాత్రులు అవుదురుగాక. సర్వే